विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभु। भूतकृत भूतभृद्भावो भूतात्मा भूतवाहन। भूतात्मा परमात्मा च मुक्तानां परमागति। अव्ययः पुरुषः साक्षी क्षेत्रज्ञो अक्षर एव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः शर्वः शिवस्थाणुर्भूतादिर्निधिर्व्ययः। सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभु। विश्वकर्मा मनुस्त्वष्टा स्थविष्ठः स्थविरो ध्रुवः। अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः। प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापति। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्। सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः। अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धे सर्वादिर्च्युतः। वृषाकपिर्मेयात्मा सर्वयोगविनिश्रितः। वसुर्वसुमनाः सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवः। अमृतः शाश्वतस्थाणुर्वरारोहो महातपः। सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः। वेदो वेदविद्व्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्दृष्टश्चतुर्भुजः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाति च। अनघो विजयो जेता विश्वयोनिः पुनर्वसु। उपेन्द्रो वामनः प्रांशुर्मोघः शुचिरुर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्य वपुः श्रीमान् मेयात्मा महाधृतिः। महिष्वासो महिभर्ता श्रीनिवासः सतां गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दाम्पति। मरीचिर्दमनो हंस सुपर्णो भुजगोत्तम। हिरण्यनाभः सुतपा पद्मनाभः प्रजापति। अमृत्यु सर्वदिक्सिंहः सन्धाता सन्धिमान स्थिरः। अजो दूर्मर्षणः शास्ता विश्रुतात्मा सुरारिहा। गुरुर्गुरुतमो धाम सत्य सत्यपराक्रम। निमिषो अनिमिषो शृग्वी वाचस्पतिरुदारधि। अग्रणिर्ग्रामणी श्रीमान् न्यायो नेता समीरण। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः। अह संवर्तको वहनिर्निलोधरणीधरः। सुप्रसादः प्रसन्नात्मा विश्वदृग्विषुभुग्विभुः। सत्कर्ता सत्कृतः साधु जह्नुर्नारायणो नरः। असङ्ख्येयो अप्रमेयात्मा विशिष्टशिष्टकृच्छुवि। सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः। वृषाहि वृषभो विष्णुर्विष्पर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुजो दूर्धरो वाग्मी महेन्द्रो वसुदो वसु। नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः। ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः। ऋद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करदुतिः। अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः। औषधं जगतः सेतुः सत्यधर्मपराक्रमः। भूतभव्य भवन्नाथः पवनः पावनो नलः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः। युगादिकृद्युगावर्तो नैकमायो महाशनः। अदृश्योऽव्यक्तरूपश्च सहस्रजित् अनन्तजित्। इष्टो अविशिष्ट शिष्टेष्ट शिखण्डी नहुसो वृष। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। अच्युतः प्रतितः प्राणः प्राणदो वासुवानुजः। अपां निधिर्धिष्ठानं प्रमत्तः प्रतिष्ठितः। स्कन्दः स्कन्दधरो धूर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः। अशोकस्तारणस्तारः शूरः सौरिर्जनेश्वरः। अनुकूलः शतावर्तः पद्मी पद्मनिभीक्षणः। पद्मनाभो अरविन्दाक्ष पद्मगर्भः शरीरभृत्। महर्धिरिद्धो वृद्धात्मा महाक्षो गरुडाध्वजः। अतुलः शर्भो भीमो समयज्ञो हविर्हरि। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः। वीक्षरो रोहितो मार्गो हेतुर्दामोदरः सः। महीधरो महाभागो वेगवान् मिताशनः। उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहः। व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः। परर्थी परमस्तुष्टः पुष्टः शुभेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नयः। वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरुधोक्षजः। ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम्। अर्थो अनर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णः स्थविष्टो धर्मयूपो महामखः। नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः। यज्ञ इज्यो महिज्यश्च क्रतुसत्रं सतां गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं। सुव्रतः सुमुखः सुष्मा सुघोषः सुखदः सुहृतः। मनोहरो जित्क्रोधो वीरबाहुर्विदारणः। स्वापनः स्ववसो व्यापी नैकात्मा नैककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। धर्मगुप्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः। गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। सोमपो अमृतपः सोमः पुरुजित् पुरुषोत्तमः। विनियोजयः सत्यसन्धो दाशाहः सात्वतां पतिः। जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः। अम्भो निदृणन्तात्मा महोदधीशयोऽन्तकः। अजो महारः स्वाभाव्यो जितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः। महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः। त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत्। महावराहो गोविन्दः सुखेणः कनकाङ्गदी। गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः। वेधा स्वाङ्गो अजितः कृष्णो दृढः सङ्कर्षणोच्युतः। वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः। भगवान् भगहानन्दी वनमाली हलायुधः। आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः। सुधन्वाखण्ड परशुर्दारुणो द्रविडप्रदः। दिविस्त्रिक्सर्वदृग्व्यासो वाचस्पतिर्योनिजः। त्रिसामा सामगः साम निर्वाणं भेषजं भिषक्। सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणं। शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुबलेशयः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिवर्ति निवृतात्मा संक्षेप्ता चेमकृच्छिवः। श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः। श्रीद श्रीश श्रीनिवास श्रीनिधि श्रीविभावन। श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः। स्वक्ष स्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः। विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः। उदीर्णः सर्वतक्षसुर्निशः शाश्वतः स्थिरः। भूषयो भूषणो भूतिर्विशोकः शोकनाशनः। अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो अप्रतिरथः प्रद्युम्नो अमितविक्रमः। कालनेमि निहावीरः शौरीशूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशिहारी। कामदेवः कामपालः कामीकान्तः कृतागमः। अनिर्देशवपुर्विष्णोर्वीरोऽनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः। ब्रह्मविद्ब्राह्मणे ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाक्रतुर्महायज्वा महायज्ञो महाहविः। स्तव्यः स्तव प्रियः स्तोत्रं स्तुतिस्तोतारणप्रियः। पूर्णः पुरयिता पुण्यः पुण्यकीर्तिर्नामयः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेव वसुर्वसुमनाहविः। सद्गतिः सत्कीर्तिः सत्ता सद्भूतिः सत्परायणः। शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः। भूतावासो वासुदेवः सर्वासु निलयोऽनलः। दर्पहा दर्पदो दृप्तो दूढरोऽथापराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान्। अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः। एको नैकः सवः कः किं यत्तत्पदमनुत्तमं। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी। वीरः विषमः शून्यो घृताशीरचलश्चलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक्। सुमेधा मेधजो धन्यः सत्यमेधाधराधरः। तेजो वृषः द्वितिधरः सर्वशस्त्रभृताम्बरः। प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः। चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात्। समावर्तो अन्वृतात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा। शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः। अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः। महाह्रदो महागर्तो महाभूतो महानिधिः। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः। अमृताशो अमृतवपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः। न्यग्रोधो दुम्बरो अस्वस्थश्चाणुरान्ध्रनिषूदनः। सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः। अमूर्तिरणघो अचिन्त्यो भयकृद्भयनाशनः। अणुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान्। अधृतः स्वधृतः स्वास्य प्राग्वंशो वंशवर्धनः। भारभृत्कथितो योगी योगी स सर्वकामद। आश्रमश्रमण क्षाम सुपर्णो वायुवाहन। धनुर्धरो धनुर्वेदो दण्डो दमयितादम। अपराजितः सर्वसहो नियन्ता नियमो यमः। सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायण। अभिप्रायः प्रियार्होर्ह प्रियकृत्प्रीतिवर्धनः। विहाय सगतिर्ज्योतिः सुरुचिर्हुद्भुग्विभु। रविर्विलोचनः सूर्य सविता रविलोचनः। अनन्तो हुद्भुग्भोक्ता सुखदो नैकजोग्रजः। अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः। सनात सनातन्तमः कपिलः कपिरप्ययः। स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः। रौद्रः कुण्डली चक्रे विक्रम्युर्जितशासनः। शब्दातिगः शब्दशः शिशिरः शर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणांवरः। विद्वतमो वितभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणः सन्तोजी अनन्तश्रीर्जितमन्युर्भयापः। चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिश। अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गद। जननो जन्मादिर्भीमो भीमपराक्रमः। आधारणीलयो धाता पुष्पहासः प्रजागर। ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवापण। प्रमाणं प्राणनीलीयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिग पूर्वस्वस्तरुस्तार सविता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहन यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधन यज्ञान्तिकृद्यज्ञगुह्यमन्यमन्नादेव च आत्मयोनिः स्वयं जातो वैखानः सामगायन देवकीनन्दन स्रष्टा क्षितिसः पापनाशनः शङ्खभृन्नन्दकी चक्री शारङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुध ॐ नमः इति।